महाराष्ट्रराज्यः महाराष्ट्रः महान् राष्ट्रः अस्ति। भारतदेशे यानि राज्यानि सन्ति तेषु महाराष्ट्रः राज्यः सर्वोत्तमः। महाराष्ट्रस्य भूतकालः यथा सुवर्णमः आसीत् तथा वर्तमानकालः अपि सुवर्णमः अस्ति। अत्रैव छत्रपति शिवाजी महाराजेन मोगलान् पराजित्य स्वशासनं प्रस्थापितम्। यः देशः वीराणाम् उद्योजकानां वाणिज्यानाम् आगरः अस्ति। महाराष्ट्रस्य राजधानी मुम्बईनगरी स्ववैभवेन उन्नतभवनैः देशे न तु विदेशे अपि चकासिता। महाराष्ट्रराज्ये कोकणः विभागः स्वनैसर्गिकः सौन्दर्येन नैकान् पर्यटकान् आकर्षयन्ति। कोकण प्रदेशे नैकानां हरितवृक्षाणां पर्वतानां दर्शनं भवति। यत्र शीतमयं वायुम् अनुभवन् मनः सन्तुष्टः भवति। महाराष्ट्रराज्ये पश्चिमविभागे धान्यस्य दर्शनं भवति। आधुनिकप्रकारेण कृषिकार्यं भवन् अत्र दृश्यते। विदर्भः मराठवाडा विभागः महाराष्ट्रराज्यस्य गौरवं वर्धयन्ति। अस्मिन् राज्ये अहं जनिलवत् इति मे परमं भाग्यं मन्ये।